ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे। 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 ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रयः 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 प्राप्तिनिमित्ताय नमः सोमार्धधारिणे। ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रियः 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 प्राप्तिनिमित्ताय नमः सोमार्धधारिणे। ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रः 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 प्राप्तिनिमित्ताय नमः सोमार्धधारिणे। ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः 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 प्राप्तिनिमित्ताय नमः सोमार्धधारिणे।